ॐ श्री परमात्मने नमः ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः अथ द्वादशोऽध्यायः अर्जुन उवाच अर्जुन उवाच एवं सततयुक्ताये एवं सततयुक्ताये भक्तास्त्वां पर्युपासते भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं ये चाप्यक्षरमव्यक्तं चाप्यक्षरम तेषां के योगवित्तमाः तेषां के योगवित्तमाः श्रीभगवानुवाच श्रीभगवानुवाच मय्या वेश्य मनो ये मां मय्या वेश नित्ययुक्ता उपासते नित्ययुक्ता उपासते श्रद्धया परोपेतास् श्रद्धया परयोपेता सेमेयुक्ततमा मताः सेमेयुक्ततमा मता क्षरमनिर्देश्यम् ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च सर्वत्र गमचिन्त्यञ्च ऊटस्थमचलन्ध्रुवं कूटस्थमचलन् ध्रुवं सन्नियमेन्द्रियग्रामम् नीयमेन्द्रियग्रामं सर्वत्र समबुद्धयः सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः सर्वभूतहितेरताः क्लेशोऽधिकतरस्तेषां क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्त चेतसाम् अव्यक्तासक्त चेतसाम् अव्यक्ता हि गतिर्दुःखन् अव्यक्ता हि गतिर्दुःखन् देहवद्भिरवाप्यते देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि येतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः मयि सन्यस्य मत्पराः अनन्येनैव योगेन अनन्येनैव योगेन मान्ध्यायन्त उपासते मान्ध्यायन्त उपासते तेषामहं समुद्धर्ता एषामहं समुद्धर्ता मृत्युसंसारसागरात् मृत्युसंसारसागरात् भवामि न चिरात् पार्थ भवामि न चिरात् पार्थ मय्यावेशित वेषितचेतसां मय्या वेशितचेतसां मय्येव एव मन आधत्स्व मयि मनः आधत्स्व मयि बुद्धिं निवेशय मयि बुद्धिर्निवेशय निवसिष्यसि मयि निवसिष्यसि मयि अत ऊर्ध्वं न संशयः अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुम् अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् न शक्नोषि मयि स्थिरम् अभ्यासयोगे न ततो अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय मामिच्छाप्तुं धनञ्जय अभ्यासेप्यसमर्थोऽसि अभ्यासेप्यसमर्थोऽसि मत्कर्म परमो भव मत्कर्म परमो भव मदर्थमपि कर्माणि मदर्थमपि कर्माणि पूर्वं सिद्धिमवाप्स्यसि पूर्वं सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः हा। कर्तुम् उद्योगमाश्रितः सर्वकर्मफलत्यागन् सर्वकर्मफलत्यागन् ततः कुर्यातात्मवान् ततः कुर्यातात्मवान् श्रेयो हि ज्ञानमभ्यासात् श्रेयो हि ज्ञानमभ्यासा ज्ञानात् विशिष्यते ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस् फलत्यागस् ज्ञानात् कर्म फलत्यागस् त्यागाच्छान्तिरनन्तरम् यागान्तिरनन्तरम् अद्वेष्टा सर्वभूतानाम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च मैत्रः करुण एव च निर्ममो निरहङ्कार निर्ममो निरहङ्कार समदुःख सुख क्षमी समदुःख सुख क्षमी सन्तुष्टः सततं योगी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर् मय्यर्पितमनो बुद्धि यो मद्भक्तः मे प्रियः यो मद्भक्तः मे प्रियः यस्मान्नो द्विजते लोपो यस्मान्नो द्विजते लोपो लोकान्नो द्विजते चयः लोकान्नो द्विजते चयः हर्षामर्षभयो अर्शा द्वेगैर् हर हर्षा मुक्तो यः स च मे प्रियः मुक्तो यः स च मे प्रियः अनपेक्षश्चुचिर्दक्ष अनपेक्ष शुचिर्दक्ष उदासीनो गतव्यथः उदासीनो गतव्यतः सर्वारम्भपरित्यागी सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः यो न ऋष्यति न द्वेष्टि यो न ऋष्यति न द्वेष्टि न शोचति न काङ्क्षति न शोचति न काङ्क्षति शुभाशुभ परित्यागी शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः भक्तिमान्यः स मे प्रियः मित्रे च समःशत्रौ च मित्रे च तथा मानापमानयोः तथा मानापमानयोः शीतोष्णसुखदुःखेषु शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः समस्सङ्गविवर्जितः तुल्यनिन्दास्तु तिर्मौनी तुल्यनिन्दास्तु तिर्मौनि सन्तुष्टो येन केनचित् सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर् तिर्भक्तिमान् मे प्रियो नरः भक्तिमान् मे प्रियो नरहा इे तु धर्म्यामृतमिदम् धर्म्यामृतमिदं यथोक्तं पर्युपासते यथोक्तं पर्युपासते श्रद्धधाना मत्परमा श्रद्धधाना मत्परमा भक्तास्तेऽव मे प्रियाः भक्तास्तेऽव मे प्रियाः ॐ तत्सद्दिति ॐ तत्सद्दिति श्रीमद्भगवद्गीतासूपनिषत्सु श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् ब्रह्मविद्यायाम् योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम भक्तियोगो नाम द्वादशोऽध्यायः द्वादशोऽध्यायः हरये नमः हरे नमः हरये नमः हरये नमः हरये नमः हरये नमः